ओम श्री परमात्मने नमः। राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अष्टदधानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते नित्यसंसारवर्त्मनि। मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमहेश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनाः। यथाकाशस्थितो नित्यं वायुः सर्वत्र महान् तथा सर्वाणि भूतानि मत्स्थानीति पदारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरं। हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीं आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः हरन्त्यनन्यमनसो ज्ञात्वा भूतानि मौयम्। सततं कीर्तयन्तो मां यतन्तश्च दृढौ यताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते। एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम्। अहं क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहम् अग्निरहं तं। पितामहस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। गतिर्भक्ताः प्रभुः साक्षी हिमाशरणं श्रुतु प्रलयस्थानं निधानं बीजमूलं। तपाम्यहमहं वशं निगृह्णामि च अमृतं चैव मृत्युश्च सरसश्च अर्जुनः। त्रैविद्या मां सोमपाः पूतपापाः यज्ञैरिष्ट्वा स्वगतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम्। अश्नन्ति दिव्यान् दिविदेव भोगान् ते त्वं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति। एवं त्रैगम्यमनुप्रपन्ना गतागतिं कामां कामा लभन्ते। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। एकेऽन्यदेवता भक्त्या यजन्ते शठान्विताः तेऽपि मामेव कौन्तेय यजन्ते विधिपूर्वकम्। अहं हि सर्वयज्ञ
शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि मे भक्तः प्रणश्यति मामे पार्थ विपासित्य एके शिवापयोनिः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणाः पुण्या भक्ताराय श्रेयस्तथा अनित्यमसुखं लोकं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्तैवम् आत्मानं मत्परायणः आत्मानं मत्परायणः आत्मानं मत्परायणः। ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या